नमोस्तु देवि वाराहि जयैकारस्वरूपिणी जपित्वा भूमिरूपेण नमो भगवतः प्रिये क्रोडास्तु वाराहि देवि त्वां च नमाम्यहं वाराहि विश्वेसि मुख्यवाराहि ते नमः मुख्यवाराहि वन्दे त्वं अन्धे अन्धिनि ते नमः सर्वदुष्टप्रदुष्टानां वाक्तं नमः नमस्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिणि ते नमः रुन्दे रुन्धिनि वन्दे त्वां नमो देवी तु मोहिनी ॐ ऐं ह्रीं श्रीं ऐं लौ ऐं नमो भगवति वार्ताली वार्ताली वाराहि वाराहि वराहमुखि वराहमुखी अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानाम् सर्वेषाम् वाप्सिद्ध चक्षुर् मुगति चिह्वा स्तम्भनं कुरु कुरु शीघ्रं वस्यम् ऐं दग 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 जग जग अस्त्राय पट देहि मे सकलान् कामान् वाराही जगदीश्वरे नमस्तुभ्यं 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 नमो नमः किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विदानुवदच्चितायां किं दुष्करं त्वयि सकृत्स्मृतिमागतायां किन्दुज्जयं त्वयि कृतस्तुतिवादपुंसा